वेदिरस्यदिवेदि स्वाहा स्वाहा वेदिरसि वेदिरस्यदिवेदिर्वेदिरसि बर्हिषे बर्हिषे दिवेदिर्वेदिरसि बर्हिषे अधिबर्हिषे बर्हिषे स्थिति बर्हिषे त्वा त्वा बर्हिषे यदि बर्हिषे त्वा बर्हिषे त्वा त्वा बर्हिषे बर्हिषे त्वा स्वाहा स्वाहा त्वा बर्हिषे बर्हिषे त्वा स्वाहा त्वा स्वाहा स्वाहा त्वा त्वा स्वाहा बर्हिर् बर्हिः स्वाहा त्वा त्वा स्वाहा बर्हिः स्वाहा बर्हिर् बर्हिः स्वाहा स्वाहा बर्हिरस्यदि बर्हिः स्वाहा स्वाहा बर्हिरसि बर्हिरस्यदि बर्हिर् बर्हिरसि सृभ्यः सृभ्योऽदि बर्हिर् बर्हिरसि सृभ्यः अधिसृभ्यः सृभ्योऽस्यदि सृभ्यस्त्वा त्वा सृभ्योऽस्यदि सृभ्यस्त्वा सृभ्यस्त्वा त्वा सृभ्यः सृभ्यस्त्वा स्वाहा स्वाहा त्वा सृभ्यः सृभ्यस्त्वा स्वाहा सृभ्य इति सृगोभ्यः त्वा स्वाहा स्वाहा त्वा त्वा स्वाहा दिवे दिवे स्वाहा त्वा त्वा स्वाहा दिवे स्वाहा दिवे दिवे स्वाहा स्वाहा दिवे त्वा त्वा दिवे स्वाहा स्वाहा दिवे त्वा दिवे त्वा त्वा दिवे दिवे त्वान्तरिक्षायान्तरिक्षाय त्वा दिवे दिवे त्वान्तरिक्षाय त्वान्तरिक्षायान्तरिक्षाय त्वा त्वान्तरिक्षाय त्वा त्वान्तरिक्षाय त्वा त्वान्तरिक्षाय त्वा अन्तरिक्षाय त्वा त्वान्तरिक्षायान्तरिक्षाय त्वा पृथिव्यै पृथिव्यै त्वान्तरिक्षायान्तरिक्षाय त्वा पृथिव्यै त्वा पृथिव्यै पृथिव्यै त्वा त्वा पृथिव्यै त्वा त्वा पृथिव्यै त्वा त्वा पृथिव्यै त्वा पृथिव्यै त्वा त्वा पृथिव्यै पृथिव्यै त्वा स्वधा स्वधा त्वा पृथिव्यै पृथिव्यै त्वा स्वधा त्वा स्वधा स्वधा त्वा त्वा स्वधा पितृभ्यः पितृभ्यः स्वधा त्वा त्वा स्वधा पितृभ्यः स्वधा पितृभ्यः पितृभ्यः स्वधा स्वधा पितृभ्य ऊर्ध्वोर्ध्व पितृभ्यः स्वधा स्वधा पितृभ्य ऊर्ध्व स्वधेति स्वाहा पितृभ्य ऊर्ध्वोर्ध्व पितृभ्यः पितृभ्य ऊर्ध्वभवोर्ध्व पितृभ्यः पितृभ्य ऊर्ध्वः पितृभ्य इति पितृभ्यः ऊर्ध्वः भवोर्ध्वोर्ध्वः बर्हिजभ्यो बर्हिजभ्यो भवोर्ध्वोर्ध्वः बर्हिजभ्यः भव बर्हिजभ्यो बर्हिजभ्यो भव भव बर्हिजभ्य ऊर्ध्वोर्जा बर्हिजभ्यो भव भव बर्हिजभ्य ऊर्जा बर्हिजभ्य ऊर्ध्वोर्जा बर्हिजभ्यो बर्हिजभ्य ऊर्जा पृथिवीं पृथिवीं ऊर्जा बर्हिजभ्य ऊर्जा पृथिवीं बर्हिषद्भ्य इति बर्हिषद्भ्यः ऊर्जा पृथिवीं पृथिवीं ऊर्जोर्जा पृथिवीं गच्छत गच्छत पृथिवीं ऊर्जोर्जा पृथिवीं गच्छत पृथिवीं गच्छत गच्छत पृथिवीं पृथिवीं गच्छत विष्णोर्विष्णोर्गच्छत पृथिवीं पृथिवीं गच्छत विष्णोः गच्छत विष्णोर्विष्णोर्गच्छत गच्छत विष्णोस्तूपस्तूपो विष्णोर्गच्छत गच्छत विष्णोस्तूपः विष्णोस्तूपस्तूपो विष्णोर्विष्णोस्तूपोऽस्यति स्तूपो विष्णोर्विष्णोस्तूपोऽसि स्तूपोऽस्यति स्तूपस्तूपोऽस्योर्णामृतसमोर्णामृतसमधि स्तूपस्तूपोऽस्योर्णामृतसम् अस्योर्णामृतसमोर्णामृतसमस्यस्योर्णामृतसंत्वा ऊर्णामृतसंत्वात्पूर्णामृतसमोर्णामृतसंत्वास्तृणामि स्तृणामि त्वोर्णामृतसंत्वास्तृणामि ऊर्णामृतसमित्योर्णा मृतसम् वास्तृणामि स्तृणामि त्वास्तृणामि स्वादस्थग्नुस्वादस्थग्नुस्तृणामि त्वास्तृणामि स्वादस्थम् तृणामि स्वादस्थग्नुस्वादस्थग्नुस्तृणामि स्तृणामि स्वादस्थम् देवेभ्यो देवेभ्यः स्वादस्थग्नुस्तृणामि
स्वादस्थम् देवेभ्यः स्वादस्थम् देवेभ्यो देवेभ्यः स्वादस्थम् देवेभ्यो गन्धर्वो गन्धर्वो देवेभ्यः स्वादस्थम् देवेभ्यो गन्धर्वः स्वादस्थमिति सु आदस्थम् देवेभ्यो गन्धर्वो गन्धर्वो देवेभ्यो देवेभ्यो गन्धर्वो गन्धर्वो देवेभ्यो गन्धर्वोऽसि गन्धर्वोऽस्ति गन्धर्वो गन्धर्वो विश्वावसुर्विश्वावसुरति गन्धर्वो गन्धर्वो विश्वावसुः अति विश्वावसुर्विश्वावसुरस्यति विश्वावसुर्विश्वस्मात् विश्वस्मात् विश्वावसुरस्यति विश्वावसुर्विश्वस्मात् विश्वावसुर्विश्वस्मात् विश्वस्मात् विश्वावसुर्विश्वावसुर्विश्वस्मात् ईशत ईशतो विश्वस्मात् विश्वावसुर्विश्वावसुर्विश्वस्मात् ईशतः विश्वावसुरिति विश्वावसुः विश्वस्मादीशत ईशतो विश्वस्मात् विश्वस्मादीशतो यजमानस्य यजमानस्येशतो विश्वस्मात् विश्वस्मादीशतो यजमानस्य ईशतो यजमानस्य यजमानस्येशत ईशतो यजमानस्य परिधिः परिधिर्यजमानस्येशत ईशतो यजमानस्य परिधिः यजमानस्य परिधिः परिधिर्यजमानस्य यजमानस्य परिधिरिड इडस्परिधिर्यजमानस्य यजमानस्य परिधिरिडः परिधिरिड इडस्परिधिः परिधिरिड ईडित ईडित इडस्परिधिः परिधिरिड ईडितः परिधिरिति परिधिः इड ईडित ईडित इड इड ईडित इन्द्रस्येन्द्रस्येडित इड इड ईडित इन्द्रस्य ईडित इन्द्रस्येन्द्रस्येडित ईडित इन्द्रस्य बाहुर्बाहुरिन्द्रस्येडित ईडित इन्द्रस्य बाहुः इन्द्रस्य बाहुर्बाहुरिन्द्रस्येन्द्रस्य बाहुरस्य बाहुरिन्द्रस्येन्द्रस्य बाहुरसि बाहुरस्यति बाहुर्बाहुरसि दक्षिणो दक्षिणोऽसि बाहुर्बाहुरसि दक्षिणः असि दक्षिणो दक्षिणोऽस्यसि दक्षिणो यजमानस्य यजमानस्य दक्षिणोऽस्यसि दक्षिणो यजमानस्य यो वैताम् ब्रह्मणो वेद अमृतेनावृताम् पुरीम् तस्मै ब्रह्मज ब्रह्म च आयुः कीर्तिम् प्रजाम् ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् वक्त्राब्जे भाग्यलक्ष्मी करतलकमले सर्वदा दान लक्ष्मी दोर्दण्डे वीरलक्ष्मी हृदय सरसिजे भूतकारुण्यलक्ष्मी खड्गाग्रे शौर्यलक्ष्मी निखिल गुणगणाडंबरे कीर्तिलक्ष्मी सर्वांगे सौम्य लक्ष्मी मयि तु विजयतां सर्वसाम्राज्य लक्ष्मी गरुडाचलाधीषु घनवक्षमुननुल्डि
గరుడాచలాధీషు ఘనవక్ష ముననుడి గరుడాచలాధీషు ఘనవక్షమునుడి పరమానంద సంభరిత వై గరుడాచలాధీషు ఘనవక్షమునుడి పరమానంద సంభరిత వై నెరతనములు చూపి నెరతనములు చూపి నెరతనములు చూపి నిరంతరము నాథుని నెరతనములు చూపి నిరంతరము నాథుని హర్షింపగజేసి తివిగాదము మా హర్షింపగజేసి తివిగాదము మాలమేలు మంగ నీవభినవ రూపము జలజాక్షు కన్నులకు సవులిచ్చేవము మాలమేలు మంగ నీవభినవ రూపము రెట్టడి శ్రీ వెంకటరాయునికి నీవు రెట్టడి శ్రీ వెంకటరాయునికి నీవు రెట్టడి శ్రీ వెంకటరాయునికి నీవు పట్టపురాణివై పరగూచు రెట్టడి శ్రీ వెంకటరాయునికి నీవు పట్టపురాణివై పరగూచు బట్టి మాకు లిగిరించి వట్టి మాకు లిగిరించి వట్టి మాకు లిగిరించి వలపు మాటల విభుని వట్టి మాకు లిగిరించి వలపు మాటల విభుని వట్టి మాకు లిగిరించి వలపు మాటల విభుని జట్టి గోనియురమున జట్టి గోనియురమున జటి గోనియురమున సతమై దివి గాదమ్మ జటి గోనియురమున సతమై దివి గాదమ్మ మేలు మంగ నీవభినవ రూపము జలజాక్షు కన్నులకు సవులిచ్చేవము మాలమేలు మంగ నీవభినవ రూపము జలజాక్షు కన్నులకు సవులిచ్చేవము
मैत्रीं भजत अखिलहृजेत्री मैत्रीं भजत अखिलहृजेत्री मैत्रीं भजत अखिलहृजेत्री आत्मवदेव परानपि पश्यत आत्मवदेव परानपि पश्यत आत्मवदेव परानपि पश्यत युद्धं त्यजत स्पर्धां त्यजत युद्धं त्यजत स्पर्धां त्यजत त्यजत परेष्वक्रममाक्रमणं त्यजत परेष्वक्रममाक्रमणं मैत्रीं भजत अखिलहृजेत्री मैत्रीं भजत अखिलहृजेत्री जननी पृथ्वी कामदुघास्ते जननी पृथ्वी कामदुघास्ते जननी पृथ्वी कामदुघास्ते जनको देवः सकलदयाळो जनको देवः सकलदयाळो दाम्यत दत्त दयध्वं जनत दाम्यत दत्त दयध्वं जनत दाम्यत दत्त दयध्वं जनत श्रेयो भूयात् सकलजनानां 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 ದೇವಬಂದಾನಮ್ಮ ಸ್ವಾಮಿ ಬಂದಾನೋ ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದಾನೋ ದೇವಬಂದಾನಮ್ಮ ಸ್ವಾಮಿ ಬಂದಾನೋ ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದಾನೋ ದೇವಬಂದಾನಮ್ಮ ಸ್ವಾಮಿ ಬಂದಾನೋ ಬಂದ
ಸ್ವಾಮಿ ಬಂದಾನು ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದಾನು ನಿಗಮ ಗೋಚರ ಬಂದ ನಿತ್ಯ ತೃಪ್ತನು ಬಂದ ನಿಗಮ ಗೋಚರ ಬಂದ ನಿತ್ಯ ತೃಪ್ತನು ಬಂದ ನಿಗಮ ಗೋಚರ ಬಂದ ನಿತ್ಯ ತೃಪ್ತನು ಬಂದ ನಗಮುಖ ಪುರಂದರ ವಿಠಲ ಬಂದನು ನಗಮುಖ ಪುರಂದರ ವಿಠಲ ಬಂದನು ದೇವ ಬಂದಾನಮ್ಮ ಸ್ವಾಮಿ ಬಂದಾನು ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದನು ದೇವ ಬಂದಾನಮ್ಮ ಸ್ವಾಮಿ ಬಂದಾನು ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದನು ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದನು ದೇವರ ದೇವ ಶಿಖಾಮಣಿ ಬಂದನು ನೀ ಮಾಯೆಯೊಳಗೋ ನಿನ್ನೋಳು ಮಾಯೆಯೋ ನೀ ಮಾಯೆಯೊಳಗೋ ನಿನ್ನೋಳು ಮಾಯೆಯೋ ನೀ ದೇಹದೊಳಗೋ ನಿನ್ನೋಳು ದೇಹವೋ ಹರಿಯ ನೀ ಮಾಯೆಯೊಳಗೋ ನಿನ್ನೋಳು ಮಾಯೆಯೋ
ॐ